श्री सूर्य सहस्त्रनाम स्तोत्रम् ध्यानम् धेयः सदा सवित्रिमंडल मध्यवर्ती नारायणः सरसिजासन सन्निविष्टः केयूर्वान मकलकुंडलवान किरीटी हारी हिरणमय वपुर धृतशंख चक्रः ओम विश्वविद्विश्वजितकर्ता विश्वात्मा विश्वतो मुखः विश्वेश्वरो विश्वयोनिर नियतात्मा जितेन्द्रियः कालाश्रयः कालकर्ता कालः कालनाशनः महायोगी महासिद्धिर महात्मा सुमहाबलः प्रभुर्विभुरभूतनाथो भूतात्मा भुवनेश्वरः भूतभव्यो भावितात्मा भूतान्तःकरणं शिवः शरण्यः कमलानन्दो नन्दनो नन्दवर्धनः वरेण्यो वरदो योगी सुसंयुक्तः प्रकाशकः प्राप्तयानः परप्राणः पूतात्मा प्रयतः प्रियः नयः सहस्रपात् साधुर दिव्यकुण्डलमण्डितः अव्यंगधारी धीरात्मा सविता वायुवाहनः समाहिता मतिर्दाता विधाता कृतमंगलः कपरदीकल्पपादुद्रः सुमना धर्मवत्सलः समायुक्तो विमुक्तात्मा कृतात्मा कृतिनां वरः अविचिन्त्य वपुः श्रेष्ठो महायोगी महेश्वरः कान्तः कामारिरादित्यो नियतात्मा निराकुलः कामः कारुणिकः कर्ता कमलाकरबोधनः सप्तसप्तिरचिन्त्यात्मा महाकारुणिकोत्तमः संजीवनो जीवनाथो जयो जीवो जगत्पतिः अयुक्तो विश्वनिलयः संविभागे वृषध्वजः वृषाकपिः कल्पकर्ता कल्पान्तकर्णो रविः एकचक्ररथो मौनी सुरथो रथिनां वरः सक्रोधनो रश्मिमाली तेजो राशिर्विभावसुः दिव्यकृद्यन कृद्देवो देवदेवो दिवस्पतिः दीननाथो हरो होता दिव्यबाहुर्दिवाकरः यज्ञो यज्ञपतिः पूषा स्वर्णरेतः परावरः परापरज्ञस्तरणी रंशुमाली मनोहरः प्राज्ञः प्राज्ञपतिः सूर्यः सविता विष्णुरंशुमान् सदा गतिर्गन्धवोहौ विहितो विधिराशुगः पतंगः पतगः स्थाणुर अंगो विहगो वरः हर्यश्वो हरिताश्वश्च हरिदश्वो जगत्प्रियः त्र्यंबकः सर्वदमनो भावितात्मा विषग्वरः आलोककृल्लोकनाथो लोकालोक नमस्कृतः कालः कल्पान्तको वहनिस्तपनः संप्रतापनः विरोचनो विरूपाक्षः सहस्राक्षः पुरन्दरः सहस्ररश्मिरमिहिरो विविन्धाम्बरभूषणः खगः प्रतर्दनो धन्यो हयगो वाग्विशारदः श्रीमान् शिशिरो वाग्मी श्रीपतिः श्रीनिकेतनः श्रीकण्ठः श्रीधरः श्रीमान् श्रीनिवासो वसुप्रदः कामचारी महामायो महोग्रो विदितामयः तीर्थक्रियावान् सुनयो विभक्तो भक्तवत्सलः कीर्तिः कीर्तिकरो नित्यः कुण्डलीकवचीरथे हिरण्यरेतः सप्ताश्वः प्रयतात्मा परन्तपः बुद्धिमानवरश्रेष्ठो रोचिष्णुः पाकशासनः समुद्रो धनदो धाता मान्धाता कष्मलापः तमोग्नो ध्वान्तः वहनिर् होतांतः कर्णो गुहः पशुमान् प्रयतानन्दो भूतेशः श्रीमतां वरः नित्योदितो नित्यरथः सुरेशः सुरपूजितः अजितो विजितो जेता जंगमस्थावरात्मकः जीवानन्दो नित्यगामी विजेता विजयप्रदः परजन्योऽग्निः स्थितिः स्थेयः स्थिविरोथ निरञ्जनः प्रद्योतनोरथारूढः सर्वलोकप्रकाशकः
ध्रुवो मेषे महावीर्यो हंसः संसार तारकः सृष्टिकर्ता क्रिया हेतुर मार्तंडो मरुतां पतिः मरुत्वान् दहनस्त्वष्टा भगो भर्गोर्यमा कपिः वरुणेशो जगन्नाथः कृतकृत्यः सुलोचनः विवस्वान् भानुमान् कार्यः कारणस्तेजसां निधिः असंगगामी तिग्माशुर घरमांशुर्दीप्तिदीतितिः सहस्रदिधितिर्बृह्नः सहस्रांशुर्दिवाकरः गभस्तिमान् दीधितिमान् सग्वी मणिकुलद्युतिः भास्करः सुरकार्यज्ञः सर्वज्ञस्तीक्ष्णदीधितिः सुरज्येष्ठः सुरपतिर् बहुज्ञो वचसां पतिः तेजोनिधिर्बृहत्तेजा बृहत्कीर्तिर्बृहस्पतिः अहिमानुर्जितो धीमा नामुक्तः कीर्तिवर्धनः महावैद्यो गणपतिर् धनेशो गणनायकः तीव्रप्रतापनस्तापी तापनो विश्वतापनः कार्तस्वरो हृषीकेशः पदमानन्दोऽतिनिन्दितः पद्मनाभोऽमृताहारः स्थिमान् केतुमान्नभः अनाद्यन्तोच्युतो विश्वो विश्वामित्रो घृणिर्विराट् आमुक्तकवचो वाग्मी कंचुकी विश्वभावनः अनिमित्तगतिः श्रेष्ठः शरण्यः सर्वतो मुखः विगाही वेणुसरसः समायुक्तः समाक्रतुः धर्मकेतुर्धर्मरतिः संहर्ता संयमो यमः प्रणतार्तिहरो वायुः सिद्धकार्यो जनेश्वरः नभो विगाहनः सत्यः सवितात्मा मनोहरः हारिहरिर्हरो वायुर् ऋतुः कालानद्युतिः सुखसेव्यो महातेजा जगतामेककारणम् महेन्द्रो विष्टुतः स्तोत्रं स्तुतिहेतुः प्रभाकरः सहस्रकर आयुष्मान् अरोषः सुखदः सुखी व्याधिः सुखदः सौख्यं कल्याणः कलतां वरः आरोग्यकारणं सिद्धिर् ऋद्धिर्वृद्धिर्बृहस्पतिः हिरण्यरेता आरोग्यं विद्वान् ब्रध्नो बुधो महान् प्राणवान् धृतिमान् धर्मो कर्मकर्ता रुचिप्रदः सर्वप्रियः सर्वसहः सर्वशत्रुविनाशनः प्रांशुर्विद्योतनोद्योतः सहस्रकिरणः कृते केयूरे भूषणोद्भासे भासितो भासनो नलः शरण्यार्तिहरो होता खद्योतः खगसत्तमः सर्वद्योतो भवद्योतः सर्वद्युतिकरो मतः कल्याणः कल्याणकरः कल्यः कल्यकरः कविः कल्याणकृतकल्यवपुः सर्वकल्याणभाजनं शान्तिप्रियः प्रसन्नात्मा प्रशान्तः प्रशमप्रियः उदारकर्मा सुनयः सुवर्चावर्चसोज्ज्वलः वर्चस्वी वर्चसामीषस्त्रैलोक्येषो वशानुगः तेजस्वी सुयशा वर्ष्मी वर्णाध्यक्षो बलिप्रियः यशस्वी तेजो निलयस्तेजस्वी प्रकृतिस्थितः आकाशगः शीघ्रगति राशुगो गतिमान् खगः गोपतिर्ग्रह देवेषु गोमानेकः प्रभञ्जनः जनिता प्रजनो जीवो दीपः सर्वप्रकाशकः सर्वसाक्षी योगनित्यो नभस्वानसुरान्तकः रक्षोघ्नो विघ्नशमनः किरीटे सुमनः प्रियः मरीचिमाली सुमतिः कृताभिख्यविशेषकः शिष्टचारी शुभाकारः स्वचाराचारतत्परः मन्दारो माठरो वेणुः शुधापः श्मपतिर्गुरुः सुविशिष्टो विशिष्टात्मा विधेयो ज्ञानशोभनः महाश्वेतः प्रियो ज्ञेयः सामगो मोक्षदायकः सर्ववेदप्रगीतात्मा सर्ववेदलयो महान् वेदमूर्तिश्चतुर्वेदो वेदभृद्वेदपारगः क्रियावानसितो जिष्णुर वरीयांशुर्वरप्रदः व्रतचारी व्रतधरो लोकबन्धुरलङ्कृतः अलङ्काराक्षरो वेद्यो विद्यावान् विदिताशयः आकारो भूषणो भूष्यो भूष्णुर्भुवनपूजितः चक्रपाणिर्ध्वजधरः
सुरेशो लोकवत्सलः वाग्मीपतिर महाबाहुः प्रकृतिर विकृतिर गुणः अंधकारापहश्रेष्ठो युगावर्तो युगादिकृत अप्रमेयः सदा योगी निरहंकार ईश्वरः शुभप्रदः शुभशास्ता शुभकर्मा शुभप्रदः सत्यवान् श्रुतिमानुच्चैर् नकारो बृद्धिदो नलः बलभृद बलो बंधुर मतिमान बलिनां वरः अनंगो नागराजेन्द्रः पद्मयोनिर्गणेश्वरः संवत्सर ऋतुरनेता कालचक्र प्रवर्तकः पदमेक्षणः पद्मयोनिः प्रभावानमरः प्रभुः सुमूर्तिः सुमतिः सोमो गोविंदो जगदादिजः पीतवासाः कृष्णवासाः दिग्वाशास्त्विन्द्रियातिगः अतीन्द्रियोनेकरूपः स्कंदः परपुरंजयः शक्तिमांजलधृग्भाग्स्वान् मोक्षहेतुरयो निजः सर्वदर्शेजितादर्शो दुःस्वप्नाशुभनाशनः मांगल्यकर्ता तरणिर् वेगवान् कश्मलापः स्पष्टाक्षरो महामंत्रो विशाखो यजनप्रियः विश्वकर्मा महाशक्तिर् द्युतिरीशो विहंगमः विचक्षणो दक्ष इन्द्रः प्रत्यूषः प्रियदर्शनः अखिन्नो वेदनिलयो वेदविद्वितराशयः प्रभाकरो जितरिपुः स्वजनो ऋणसारथिः कुनाशी सुरतः स्कंदो महितो भीमतो गुरुः ग्रहराजो ग्रहपतिर ग्रहनक्षत्रमण्डलः भास्करः सततानन्दो नन्दनो नरवाहनः मंगलोथ मंगलवान् मांगल्यो मंगलावहः मंगल्यचारुचरितः शीर्णः सर्वव्रतो व्रते चतुरमुखः पद्ममाली पूतात्मा प्रणतार्तिहां अकिंचनः सतामीशो निर्गुणो गुणवांचुचिः संपूर्णः पुंडरीकाक्षो विधेयो योगतत्परः सहस्रांशुः क्रतुमतिः सर्वज्ञः सुमतिः सुवाक् सुवाहनो माल्यदामां कृताहारो हरिप्रियः ब्रह्मा प्रचेताः प्रथितः प्रयतात्मा स्थिरात्मकः शतविन्दुः शतमुखो गरीयाननलप्रभः धीरो महत्तरो विप्रः पुराणपुरुषोत्तमः विद्याराजाधिराजो हि विद्यावान् भूतिदः स्थितः अनिर्देश्य वपुः श्रीमान् विपाम्पा बहुमङ्गलः स्वस्थितः सुरथः स्वर्णो मोक्षदो बलिकेतनः निर्द्वन्द्वो द्वन्द्वः सर्गः सर्वगः सम्प्रकाशकः दयालुः सूक्ष्मधीः शान्तिः क्षेमाक्षेमस्थितिप्रियः भूधरो भूपतिर्वक्ता पवित्रात्मा त्रिलोचनः महावराहः प्रियकृद्दा दाता भोक्ता भयप्रदः चक्रवर्ती धृतिकरः सम्पूर्णोऽर्थमहेश्वरः चतुर्वेदधरो चिन्त्यो विनिन्द्यो विविधाशनः विचित्ररथ एकाकी सप्तसप्तिः परात्परः सर्वोददिस्थितिकरः स्थितिस्थेयः स्थितिप्रियः निष्कलः पुष्कलो विभुर वसुमान् वासवप्रियः पशुमान् वासवस्वामी वसुधामा वसुप्रदः बलवान् ज्ञानवास्तात्व मोङ्कारस्त्रिषु संस्थितः संकल्पयो निर्दिनकृद भगवान् कारणापहः नीलकण्ठोधनाध्यक्ष चतुर्वेदप्रियं वदः वषट्कारोद्गाता होता स्वाहाकारो हुताहुतिः जनार्दनो जनानन्दो नरो नारायणोऽम्बुदः सन्देहनाशनो वायुर तन्वी सुरनमस्कृतः विग्रही विमलो विन्दुर विशोको विमलद्युतिः द्युतिमान् द्योतनो विद्युद विद्यावान् विदितो वली धर्मदो हिमदोहास कृष्णवर्मा सुताजितः सावित्री भावितो राजा विश्वामित्रो घृणिर्विराट
सप्तार्चि सप्तुरगः सप्तलोक नमस्कृतः संपूर्णोथ जगन्नाथः सुमनाः शोभन प्रियः सर्वात्मा सर्वकृत सृष्टिः सप्तिमान सप्तमी प्रियः सुमेधा मेधिको मेध्यो मेधावी मधुसूदनः अंगिरः पतिः कालज्ञो धूमकेतुः सुकेतनः सुखी सुखप्रदः सौख्यं कामी कांति प्रियो मुनिः संतापनः संतपनं आतपस्तपसां पतिः उमापतिः सहस्रांशुः प्रियकारी प्रियंकरः प्रीतिर्विमन्युरम्भोत्थः खञ्जनो जगतां पतिः जगत पिता प्रीतमनाः सर्वः खरवो गुहोचलः सर्वगो जगदानन्दो जगन्नेता सुरारिहा श्रेयः श्रेयस्करो ज्यायान् महानुत्तम उद्भवः उत्तमो मेरु मेयोथ धरणो धरणीधरः धराध्यक्षो धर्मराजो धर्मा धर्म प्रवर्तकः रथाध्यक्षो रथगतिस् तरुणस्तनितिनो नलः उत्तरोनुत्तरस्तापी अवाक्पतिरतां पतिः पुण्यसंकीर्तनः पुण्यो हेतुरलोकत्रयाश्रयः स्वरभानुर्विगतानन्दो विशिष्टोत्कृष्टकर्मकृत व्याधिप्राणाशनः क्षेमः शूरः सर्वजितांवरः एकरथो रथाधीशः पिता शनैश्चरस्य हि वैवस्वत गुरुर्मृत्युर्धर्मनित्यो महाव्रतः प्रलम्बहारा सञ्चारी प्रद्योतोद्योतितानलः संतापहृतपरो मन्त्रो मन्त्रमूर्तिर्महाबलः श्रेष्ठात्मा सुप्रियः शम्भुर मरुतामीश्वरेश्वरः संसारगतिविच्चेत्ता संसारार्णवतारकः सप्तजिह्वः सहस्रार्ची रत्नगर्भो पराजितः धर्मकेतुरमेयात्मा धर्मा धर्मवरप्रदः लोकसाक्षी लोकगुरुर् लोकेशश्चण्डवाहनः धर्मयूपो यूपवृक्षो धनुष्पाणिर्धनुर्धरः पिनाकदृङ्होत्साहो महामायो महाशनः वीरः शक्तिमतां श्रेष्ठः सर्वशस्त्रवृताङ्गवरः ज्ञानगम्यो दुराराध्यो लोहिताङ्गो विवर्धनः खगोऽन्धो धर्मदो नित्यो धर्मकृच्चित्रविक्रमः भगवानात्मवान् मन्त्रक्षरो नीललोहितः एकोनेकस्त्रयी कालः सविता सिमितञ्जयः शारङ्धन्वानलो भीमः सर्वप्रहरणायुधः सुकर्मा परमेष्टी च नाकपाली दिविस्थितः वदान्यो वासुकिर्दैद्यः आत्रेयोऽथ विपराक्रमः द्वापरः परमोदारः परमो ब्रह्मचर्यवान् उदेच्य वेषो मुकुटी पद्महस्तो हिमांशुभृत सितः प्रसन्नवदनः पद्मोदरनिभाननः सायं दिवा दिव्यवपुर निर्देश्यो महालयः महारथो महानीशः शेषः सत्त्वरजस्तमः धृतातपत्रप्रतिमो विमर्शी निर्णयः स्थितः अहिंसकः शुद्धमते रद्वितीयो विवर्धनः सर्वदो धनदो मोक्षो विहारी बहुदायकः चारुरात्रि हरो नाथो भगवान् सर्वगो व्ययः मनोहर वपुः शुभ्रः शोभनः सुप्रभावनः सुप्रभावः सुप्रतापः सुनेत्रो दिग्विदिक्पतिः राज्ञी प्रियः शब्दकरो ग्रहे शस्तिमिरापः सैंहिकेय रिपुरदेवो वरदो वरनायकः चतुर्भुजो महायोगी योगीश्वरपतिस्तथा अनादिरूपो दितिजो रत्नकान्तिः प्रभामयः जगत्प्रदीपो विस्तीर्णो महाविस्तीर्णमण्डलः एकचक्ररथ स्वर्ण रथस्वर्णशरीरधृक निरालम्बो गगनगो धर्मकर्मप्रभावकृत धर्मात्मा कर्मणां साक्षी प्रत्यक्षः परमेश्वरः मेरुसेवी सुमेधावी मेरुरक्षाकरो महान् आधारभूतो रतिमास् तथा च धनधान्यकृत पापसन्तापकर्ता च
मनोवांछितदायक रोगहरता राज्यदायी रमणीय गुणोन्द्रिणी कालत्रयानंत रूपो मुनिवृंद नमस्कृत संध्यारागकर सिद्ध संध्या वंदन वंदितः साम्राज्यदान निरतः समाराधन तोषवान भक्त दुख क्षयकरो भवसागर तारकः भयापहरता भगवान न प्रमेय पराक्रमः मनुस्वामी मनुपतिर मान्यो मन्वंतराधिपः एतत्ते सर्वमाख्यातं यनमां त्वं परिपृच्छसि नाम्नां सहस्त्रं सवितुः पाराशर्यो यदाहमे तन्यं यशस्यमायुष्यं दुःखदुःस्वप्ननाशनं बन्धमोक्षकरं चैव भानोर्नामानुकीर्तनात् यस्त्विदं शृणुयान्नित्यं पठेद्वाप्रयतो नरः अक्षयं सुखमन्नाद्यं भवेत्तस्यो प्रसादितं नृपाग्नितस्करभयं व्याधितो न भयं भवेत् विजयी च भवेन्नित्य माश्रयं परमाप्नुयात् कीर्तिमान् सुभगो विद्वान् ससुखी प्रियदर्शनः जीवेद् वर्षशतायुश्च सर्वव्याधि विवर्जितः नाम्नां सहस्त्रमिदमन्शुमतः पठेद्यः प्रातः शुचिरनियमवान् सुसमृद्धियुक्तः दूरेण तं परिहरन्ति सदैव रोगाः भूताः सुपर्णमिव सर्वमहोरगेन्द्राः ॐ विश्वविद्विश्वजितकर्ता विश्वात्मा विश्वतो मुखः विश्वेश्वरो विश्वयोनिर नियतात्मा जितेन्द्रियः कालाश्रयः कालकर्ता कालः कालनाशनः महायोगी महासिद्धिर महात्मा सुमहाबलः प्रभुर्विभुर्भूतनाथो भूतात्मा भुवनेश्वरः भूतभव्यो भावितात्मा भूतान्तःकरणं शिवः शरण्यः कमलानन्दो नन्दनो नन्दवर्धनः वरेण्यो वरदो योगी सुसंयुक्तः प्रकाशकः प्राप्तयानः परप्राणः पूतात्मा प्रयतः प्रियः नयः सहस्रपात् साधुर दिव्यकुण्डलमण्डितः अव्यङ्गधारी धीरात्मा सविता वायुवाहनः समाहितमतिर्दाता विधाता कृतमङ्गलः कपरदीकल्पपादुद्रः सुमना धर्मवत्सलः समायुक्तो विमुक्तात्मा कृतात्मा कृतिनां वरः अविचिन्त्य वपुः श्रेष्ठो महायोगी महेश्वरः कान्तः कामारिरादित्यो नियतात्मा निराकुलः कामः कारुणिकः कर्ता कमलाकरबोधनः सप्तसप्तिरचिन्त्यात्मा महाकारुणिकोत्तमः सञ्जीवनो जीवनाथो जयो जीवो जगत्पतिः अयुक्तो विश्वनिलयः संविभागे वृषध्वजः वृषाकपिः कल्पकर्ता कल्पान्तकर्णो रविः एकचक्ररथो मौनी सुरथो रथिनां वरः सक्रोधनो रश्मिमाली तेजो राशिर्विभावसुः दिव्यकृद्यन कृद्देवो देवदेवो दिवस्पतिः दीननाथो हरो होता दिव्यबाहुर्दिवाकरः यज्ञो यज्ञपतिः पूषा स्वर्णरेतः परावरः परापरज्ञस्तरणी रंशुमाली मनोहरः प्राज्ञः प्राज्ञपतिः सूर्यः सविता विष्णुरंशुमान् सदा गतिर्गन्धवोहौ विहितो विधिराशुगः पतङ्गः पतगः स्थाणुर अङ्गो विहगो वरः हर्यश्वो हरिताश्वश्च हरिदश्वो जगत्प्रियः त्र्यम्बकः सर्वदमनो भावितात्मा विषग्वरः आलोककृल्लोकनाथो लोकालोकनमस्कृतः कालः कल्पान्तको वहनिस्तपनः सम्प्रतापनः विरोचनो विरूपाक्षः सहस्राक्षः पुरन्दरः सहस्ररश्मिरमिहिरो विविन्धाम्बरभूषणः खगः प्रतर्दनो धन्यो हयगो वाग्विशारदः श्रीमान् शिशिरो वाग्मी श्रीपतिः श्रीनिकेतनः
श्रीकंठः श्रीधरः श्रीमान् श्रीनिवासो वसुप्रदः कामचारी महामायो महोग्रो विदितामयः तीर्थक्रियावान् सुनयो विभक्तो भक्तवत्सलः कीर्तिः कीर्तिकरो नित्यः कुण्डलीकवचीरथे हिरण्यरेतः सप्ताश्वः प्रयतात्मा परं तपः बुद्धिमानवरश्रेष्ठो रोचिष्णुः पाकशासनः समुद्रो धनदो धाता मान्धाता कश्मलापः तमोग्नो ध्वान्तः वहनिर् होतांतः कर्णो गुहः पशुमान् प्रयतानन्दो भूतेशः श्रीमतां वरः नित्योदितो नित्यरथः सुरेशः सुरपूजितः अजितो विजितो जेता जंगमस्थावरात्मकः जीवानन्दो नित्यगामी विजेता विजयप्रदः परजन्योऽग्निः स्थितिः स्थेयः स्थिविरोथ निरञ्जनः प्रद्योतनोरथारूढः सर्वलोकप्रकाशकः ध्रुवो मेषे महावीर्यो हंसः संसारतारकः सृष्टिकर्ता क्रियाहेतुर मार्तण्डो मरुतां पतिः मरुत्वान् दहनस्त्वष्टा भगो भर्गोर्यमा कपिः वरुणेशो जगन्नाथः कृतिकृत्यः सुलोचनः विवस्वान् भानुमान् कार्यः कारणस्तेर्जसां निधिः असङ्गगामी तिग्माशुर घरमांशुर्दीप्तिदीतिः सहस्रदिधितिर्बृह्नः सहस्रांशुर्दिवाकरः गभस्तिमान् दीधितिमान् स्रग्वी मणिकुलद्युतिः भास्करः सुरकार्यज्ञः सर्वज्ञस्तीक्ष्णदीधितिः सुरज्येष्ठः सुरपतिर् बहुज्ञो वचसाम्पतिः तेजो निधिर्बृहत्तेजा बृहत्कीर्तिर्बृहस्पतिः अहिमानुर्जितो धीमा नामुक्तः कीर्तिवर्धनः महावैद्यो गणपतिर् धनेशो गणनायकः तीव्रप्रतापनस्तापी तापनो विश्वतापनः कार्तस्वरो हृषीकेशः पदमानन्दोऽतिनिन्दितः पद्मनाभोऽमृताहारः स्थिमान् केतुमान्नभः अनाद्यन्तोच्युतो विश्वो विश्वामित्रो घृणिर्विराट् आमुक्तकवचो वाग्मी कञ्चुकी विश्वभावनः अनिमित्तगतिः श्रेष्ठः शरण्यः सर्वतोमुखः विगाही वेणुसरसः समायुक्तः समाक्रतुः धर्मकेतुर्धर्मरतिः संहर्ता संयमो यमः प्रणतार्तिहरो वायुः सिद्धकार्यो जनेश्वरः नभो विगाहनः सत्यः सवितात्मा मनोहरः हारिहरिर्हरो वायुर् ऋतुः कालानद्युतिः सुखसेव्यो महातेजा जगतामेककारणम् महेन्द्रो विष्टुतः स्तोत्रम् स्तुतिहेतुः प्रभाकरः सहस्रकर आयुष्मान् अरोषः सुखदः सुखी व्याधिः सुखदः सौख्यम् कल्याणः कलतां वरः आरोग्यकारणम् सिद्धिर् ऋद्धिर्वृद्धिर्बृहस्पतिः हिरण्यरेता आरोग्यम् विद्वान् ब्रध्नो बुधो महान् प्राणवान् धृतिमान् धर्मो कर्मकर्ता रुचिप्रदः सर्वप्रियः सर्वसहः सर्वशत्रुविनाशनः प्रांशुर्विद्योतनोद्योतः सहस्रकिरणः कृते केयूरे भूषणोद्भासे भासितो भासनो नलः शरण्यार्तिहरो होता खद्योतः खगसत्तमः सर्वद्योतो भवद्योतः सर्वद्युतिकरो मतः कल्याणः कल्याणकरः कल्यः कल्यकरः कविः कल्याणकृतकल्यवपुः सर्वकल्याणभाजनम् शान्तिप्रियः प्रसन्नात्मा प्रशान्तः प्रशमप्रियः उदारकर्मा सुनयः सुवरचा वर्चसोज्ज्वलः वर्चस्वी वर्चसामीषस्त्रैलोक्येषो वशानुगः तेजस्वी सुयशा वर्ष्मी वर्णाध्यक्षो बलिप्रियः यशस्वी तेजो निलयस् तेजस्वी प्रकृतिस्थितः आकाशगः शीघ्रगति राशुगो गतिमान् खगः गोपतिर्ग्रह देवेषु
गोमानेक प्रभंजन जनिता प्रजनो जीवो दीप सर्व प्रकाशक सर्वसाक्षी योग नित्यो नभस्वान सुरांतक रक्षोघ्नो विघ्नशमन किरीटे सुमन प्रिय मरीचिमाली सुमति कृताभिख्य विशेषक शिष्टचारी शुभाकार स्वचाराचार तत्पर मंदारो माठरो वेणु शुधापहश्म पतिर्गुरु सुविशिष्टो विशिष्टात्मा विधेयो ज्ञानशोभन महाश्वेत प्रियो ज्ञेय सामगो मोक्षदायक सर्ववेद प्रगीतात्मा सर्ववेद लयो महान् वेदमूर्तिश्चतुर्वेदो वेदभृद्वेद पारग क्रियावानसितो जिष्णुर वरीयांशुर्वर प्रद व्रतचारी व्रतधरो लोकबंधुरलंकृतः अलंकाराक्षरो वेद्यो विद्यावान् विदिताशयः आकारो भूषणो भूष्यो भूष्णुर भुवन पूजितः चक्रपाणिरध्वजधरः सुरेशो लोकवत्सलः वाग्मीपतिर्महाबाहुः प्रकृतिर्विकृतिर्गुणः अंधकारापह श्रेष्ठो युगावर्तो युगादिकृत अप्रमेयः सदा योगी निरहंकार ईश्वरः शुभप्रदः शुभशास्ता शुभकर्मा शुभप्रदः सत्यवान् श्रुतिमानुच्चैर् नकारो वृद्धिदो नलः बलभृद बलो बंधुर मतिमान् बलिनां वरः अनंगो नागराजेन्द्रः पद्मयोनिर्गणेश्वरः संवत्सर ऋतुरनेता कालचक्र प्रवर्तकः पदमेक्षणः पद्मयोनिः प्रभावानमरः प्रभुः सुमूर्तिः सुमतिः सोमो गोविंदो जगदादिजः पीतवासाः कृष्णवासाः दिग्वाशास्त्विन्द्रियातिगः अतीन्द्रियोनेकरूपः स्कंदः परपुरंजयः शक्तिमांजलधृग्भाग्स्वान् मोक्षहेतुरयो निजः सर्वदर्शेजितादर्शो दुःस्वप्नाशुभनाशनः मांगल्यकर्ता तरणिर् वेगवान् कश्मलापः स्पष्टाक्षरो महामंत्रो विशाखो यजनप्रियः विश्वकर्मा महाशक्तिर् द्युतिरीशो विहंगमः विचक्षणो दक्ष इन्द्रः प्रत्युषः प्रियदर्शनः अखिन्नो वेद निलयो वेद विद्वितराशयः प्रभाकरो जितरिपुः स्वजनो ऋणसारथिः कुनाशी सुरतः स्कंदो महितो भीमतो गुरुः ग्रहराजो ग्रहपतिर ग्रह नक्षत्रमंडलः भास्करः सततानंदो नंदनो नरवाहनः मंगलोथ मंगलवान् मांगल्यो मंगलावहः मंगल्यचारुचरितः शीर्णः सर्वव्रतो व्रते चतुरमुखः पद्ममाली पूतात्मा प्रणतार्तिः अकिंचनः सतामीशो निर्गुणो गुणवांशुचिः संपूर्णः पुंडरीकाक्षो विधेयो योगतत्परः सहस्रांशुः क्रतुमतिः सर्वज्ञः सुमतिः सुवाक् सुवाहनो माल्यदामां कृताहारो हरिप्रियः ब्रह्मा प्रचेताः प्रथितः प्रयतात्मा स्थिरात्मकः शतविन्दुः शतमुखो गरीयाननलप्रभः धीरो महत्तरो विप्रः पुराणपुरुषोत्तमः विद्याराजाधिराजो हि विद्यावान् भूतिदः स्थितः अनिर्देश्य वपुः श्रीमान् विपाम्पा बहुमङ्गलः स्वस्थितः सुरथः स्वर्णो मोक्षदो बलिकेतनः निर्द्वन्द्वो द्वन्द्वः सर्गः सर्वगः सम्प्रकाशकः दयालुः सूक्ष्मधीः शान्तिः क्षेमाक्षेमस्थितिप्रियः भूधरो भूपतिर्वक्ता पवित्रात्मा त्रिलोचनः महावराहः प्रियकृद्दा दाता भोक्ता भयप्रदः चक्रवर्ती धृतिकरः सम्पूर्णोऽर्थमहेश्वरः चतुर्वेदधरो चिन्त्यो विनिन्द्यो विविधाशनः
विचित्ररथ एकाकी सप्त सप्ति परात्परः सर्वोददि स्थितिकरः स्थितिस्थेयः स्थितिप्रियः निष्कलः पुष्कलो विभुर वसुमान् वासवप्रियः पशुमान् वासवस्वामी वसुधामा वसुप्रदः बलवान् ज्ञानवास्तात्व ओंकारस्त्रिशुसंस्थितः संकल्पयो निर्दिनकृद भगवान् कारणापहः नीलकंठो धनाध्यक्षः चतुर्वेद प्रियं वदः वषटकारोद्गाता होता स्वाहाकारो हुता हुतिः जनार्दनो जनानन्दो नरो नारायणोऽम्बुदः संदेहनाशनो वायुर तन्वी सुरनमस्कृतः विग्रही विमलो विन्दुर विशोको विमलद्युतिः द्युतिमान् द्योतनो विद्युद विद्यावान् विदितो वली धर्मदो हिमदो हास कृष्णवर्मा सुताजितः सावित्री भावितो राजा विश्वामित्रो घृणिर्विराट सप्तार्चिः सप्ततुरगः सप्तलोक नमस्कृतः सम्पूर्णोऽथ जगन्नाथः सुमनाः शोभनप्रियः सर्वात्मा सर्वकृत्सृष्टिः सप्तिमान् सप्तमी प्रियः सुमेधा मेधिको मेध्यो मेधावी मधुसूदनः अंगिरः पतिः कालज्ञो धूमकेतुः सुकेतनः सुखी सुखप्रदः सौख्यं कामी कांतिप्रियो मुनिः संतापनः संतपनं आतपस्तपसां पतिः उमापतिः सहस्रांशुः प्रियकारी प्रियंकरः प्रीतिर्विमन्युरम्भोत्थ खञ्जनो जगतां पतिः जगत पिता प्रीतमनाः सर्वः खरवो गुहोचलः सर्वगो जगदानन्दो जगन्नेता सुरारिः श्रेयः श्रेयस्करो ज्ञायान् महानुत्तम उद्भवः उत्तमो मेरुमेयोऽथ धरणो धरणीधरः धराध्यक्षो धर्मराजो धर्माधर्मप्रवर्तकः रथाध्यक्षो रथगतिस्तरुणस्त तनितिनो नलः उत्तरोनुत्तरस्तापि अवाक्पतिरतां पतिः पुण्यसङ्कीर्तनः पुण्यो हेतुरलोकत्रयाश्रयः स्वरभानुर्विगतानन्दो विशिष्टोत्कृष्टकर्मकृत व्याधिप्राणाशनः क्षेमः शूरः सर्वजितां वरः एकरथो रथाधीशः पिता शनैश्चरस्य हि वैवस्वत गुरुर्मृत्युर् धर्म नित्यो महाव्रतः प्रलम्बहारा संचारी प्रद्योतोद्योतितानलः संतापहृतपरो मंत्रो मंत्रमूर्तिर्महाबलः श्रेष्ठात्मा सुप्रियः शंभुर मरुतामीश्वरेश्वरः संसारगतिविच्चेत्ता संसारार्णवतारकः सप्तजिह्वः सहस्रार्ची रत्नगर्भो पराजितः धर्मकेतुरमेयात्मा धर्माधर्मवरप्रदः लोकसाक्षी लोकगुरुर् लोकेशश्चण्डवाहनः धर्मयूपो यूपवृक्षो धनुर्ष्पाणिर्धनुर्धरः पिनाकदृङ्होत्साहो महामायो महाशनः वीरः शक्तिमतां श्रेष्ठः सर्वशस्त्रवृताङ्गरः ज्ञानगम्यो दुराराध्यो लोहिताङ्गो विवर्धनः खगोऽन्धो धर्मदो नित्यो धर्मकृच्चित्रविक्रमः भगवानात्मवान् मन्त्रक्षरो नीललोहितः एकोनेकस्त्रयी कालः सविता सिमितञ्जयः शारङ्धन्वानलो भीमः सर्वप्रहरणायुधः सुकर्मा परमेष्टी च नाकपाली दिविस्थितः वदान्यो वासुकीर्दैद्यः आत्रेयोऽथ विपराक्रमः द्वापरः परमोदारः परमो ब्रह्मचर्यवान् उदेच्य वेषो मुकुटी पद्महस्तो हिमांशुभृत सितः प्रसन्नवदनः पद्मोदरनिभाननः सायं दिवा दिव्यवपुर निर्देश्यो महालयः महारथो महानीशः शेषः सत्त्वरजस्तमः धृतातपत्रप्रतिमो विमर्शीनिर्णयः स्थितः अहिंसकः शुद्धमते रद्वितीयो विवर्धनः
सर्वदो धनदो मोक्षो विहारी वहुदायकः चारुरात्रि हरो नाथो भगवान सर्वगो व्ययः मनोहर वपुः शुभ्रः शोभनः सुप्रभावनः सुप्रभावः सुप्रतापः सुनेत्रो दिग्विदिक्पतिः राज्ञी प्रियः शब्दकरो ग्रहेशस्तिमिरापहः सैंहिकेय रिपुरदेवो वरदो वरनायकः चतुर्भुजो महायोगी योगेश्वर पतिस्तथा अनादिरूपो दितिजो रत्नकान्तिः प्रभामयः जगत्प्रदीपो विस्तीर्णो महाविस्तीर्णमण्डलः एकचक्ररथ स्वर्ण रथ स्वर्ण शरीरधृक निरालंबो गगनगो धर्म कर्म प्रभावकृत धर्मात्मा कर्मणां साक्षी प्रत्यक्षः परमेश्वरः मेरुसेवी सुमेधावी मेरुरक्षा करो महान् आधारभूतो रतिमास् तथा च धनधान्यकृत पापसंतापकर्ता च मनोवांछितदायकः रोगहर्ता राज्यदायी रमणीय गुणोन्द्रिणी कालत्रयानन्तरूपो मुनिवृन्द नमस्कृतः संध्यारागकरः सिद्धः संध्यावन्दनवन्दितः साम्राज्यदाननिरतः समाराधनतोषवान् भक्तदुःखक्षयकरो भवसागरतारकः भयापहरता भगवान् न प्रमेयः पराक्रमः मनुस्वामी मनुपतिर मान्यो मन्वंतराधिपः एतत्ते सर्वमाख्यातं यनमां त्वं परिपृच्छसि नाम्नां सहस्त्रं सवितुः पाराशर्यो यदाहमे तन्यं यशस्यमायुष्यं दुःखदुःस्वप्ननाशनं बन्धमोक्षकरं चैव भानोर्नामानुकीर्तनात् यस्तिदं शृणुयान्नित्यं पठेद्वा प्रयतो नरः अक्षयं सुखमन्नाद्यं भवेत्तस्योपसाधितं नृपाग्नितस्करभयं व्याधितो न भयं भवेत् विजयी च भवेन्नित्य माश्रयं परमाप्नुयात् कीर्तिमान् सुभगो विद्वान् स सुखी प्रियदर्शनः जीवेद् वर्षशतायुश्च सर्वव्याधि विवर्जितः नाम्नां सहस्त्रमिदमन्शुमतः पठेद्यः प्रातः शुचिरनियमवान् सुसमृद्धियुक्तः दूरेण तं परिहरन्ति सदैव रोगाः भूताः सुपर्णमिव सर्वमहोरगेन्द्राः ॐ विश्वविद्विश्वजितकर्ता विश्वात्मा विश्वतो मुखः विश्वेश्वरो विश्वयोनिर नियतात्मा जितेन्द्रियः कालाश्रयः कालकर्ता कालः कालनाशनः महायोगी महासिद्धिर महात्मा सुमहाबलः प्रभुर्विभुर्भूतनाथो भूतात्मा भुवनेश्वरः भूतभव्यो भावितात्मा भूतान्तःकरणं शिवः शरण्यः कमलानन्दो नन्दनो नन्दवर्धनः वरेण्यो वरदो योगी सुसंयुक्तः प्रकाशकः प्राप्तयानः परप्राणः पूतात्मा प्रयतः प्रियः नयः सहस्रपात् साधुर दिव्यकुण्डलमण्डितः अव्यङ्गधारी धीरात्मा सविता वायुवाहनः समाहितमतिर्दाता विधाता कृतमङ्गलः कपरदीकल्पपादरुद्रः सुमनाधर्मवत्सलः समायुक्तो विमुक्तात्मा कृतात्मा कृतिनां वरः अविचिन्त्य वपुः श्रेष्ठो महायोगी महेश्वरः कान्तः कामारिरादित्यो नियतात्मा निराकुलः कामः कारुणिकः कर्ता कमलाकरबोधनः सप्तसप्तिरचिन्त्यात्मा महाकारुणिकोत्तमः सञ्जीवनो जीवनाथो जयो जीवो जगत्पतिः अयुक्तो विश्वनिलयः संविभागे वृषध्वजः वृषाकपिः कल्पकर्ता कल्पान्तकर्णो रविः एकचक्ररथो मौनी सुरथो रथिनां वरः सक्रोधनो रश्मिमाली तेजो राशिर्विभावसुः दिव्यकृद्यन कृद्देवो देवदेवो दिवस्पतिः दीननाथो हरो होता
दिव्यबाहुर्दिवाकर यज्ञो यज्ञपति पूषा स्वर्णरेतः परावर परापरज्ञस्तरणी रंशुमाली मनोहर प्राज्ञः प्राज्ञपति सूर्यः सविता विष्णुरंशुमान् सदा गतिर्गंधवोहौ विहितो विधिराशुगः पतंगः पतगः स्थाणुर अंगो विहगो वरः हर्यश्वो हरिताश्वश्च हरिदश्वो जगत्प्रियः त्र्यंबकः सर्वदमनो भावितात्मा विषग्वरः आलोक क्रिल्लोकनाथो लोकालोक नमस्कृतः कालः कल्पान्तको वहनिस्तपनः संप्रतापनः विरोचनो विरूपाक्षः सहस्राक्षः पुरंदरः सहस्ररश्मिरमिहिरो विविंधाम्बरभूषणः खगः प्रतर्दनो धन्यो हयगो वाग्विशारदः श्रीमान् शिशिरो वाग्मी श्रीपतिः श्रीनिकेतनः श्रीकंठः श्रीधरः श्रीमान् श्रीनिवासो वसुप्रदः कामचारी महामायो महोग्रो विदितामयः तीर्थक्रियावान् सुनयो विभक्तो भक्तवत्सलः कीर्तिः कीर्तिकरो नित्यः कुण्डलीकवचीरथे हिरण्यरेतः सप्ताश्वः प्रयतात्मा परं तपः बुद्धिमानवरश्रेष्ठो रोचिष्णुः पाकशासनः समुद्रो धनदो धाता मान्धाता कष्मलापः तमोघ्नो ध्वान्तः वहनिर् होतांतः कर्णो गुहः पशुमान् प्रयतानन्दो भूतेशः श्रीमतां वरः नित्योदितो नित्यरथः सुरेशः सुरपूजितः अजितो विजितो जेता जंगमस्थावरात्मकः जीवानन्दो नित्यगामी विजेता विजयप्रदः परजन्योऽग्निः स्थितिः स्थेयः स्थिविरोथ निरञ्जनः प्रद्योतनो रथारूढः सर्वलोकप्रकाशकः ध्रुवो मेषे महावीर्यो हंसः संसारतारकः सृष्टिकर्ता क्रियाहेतुर मार्तण्डो मरुतां पतिः मरुत्वान् दहनस्त्वष्टा भगो भर्गोर्यमा कपिः वरुणेशो जगन्नाथः कृतकृत्यः सुलोचनः विवस्वान् भानुमान् कार्यः कारणस्तेजसां निधिः असङ्गगामी तिग्माशुर घरमांशुर्दीप्तिदीतिः सहस्रदिधितिर्बृह्नः सहस्रांशुर्दिवाकरः गभस्तिमान् दीधितिमान् स्रग्वी मणिकुलद्युतिः भास्करः सुरकार्यज्ञः सर्वज्ञस्तीक्ष्णदीधितिः सुरज्येष्ठः सुरपतिर् बहुज्ञो वचसां पतिः तेजो निधिर्बृहत्तेजा बृहत्कीर्तिर्बृहस्पतिः अहिमानुर्जितो धीमा नामुक्तः कीर्तिवर्धनः महावैद्यो गणपतिर् धनेशो गणनायकः तीव्रप्रतापनस्तापी तापनो विश्वतापनः कार्तस्वरो हृषीकेशः पदमानन्दोऽतिनिन्दितः पद्मनाभोऽमृताहारः स्थिमान् केतुमान्नभः अनाद्यन्तोच्युतो विश्वो विश्वामित्रो घृणिर्विराट् आमुक्तकवचो वाग्मी कञ्चुकी विश्वभावनः अनिमित्तगतिः श्रेष्ठः शरण्यः सर्वतोमुखः विगाही वेणुसरसः समायुक्तः समाक्रतुः धर्मकेतुर्धर्मरतिः संहर्ता संयमो यमः प्रणतार्तिहरो वायुः सिद्धकार्यो जनेश्वरः नभो विगाहनः सत्यः सवितात्मा मनोहरः हारिहरिर्हरो वायुर् ऋतुः कालानद्युतिः सुखसेव्यो महातेजा जगतामेककारणम् महेन्द्रो विष्टुतः स्तोत्रं स्तुतिहेतुः प्रभाकरः सहस्रकर आयुष्मान् अरोषः सुखदः सुखी व्याधिः सुखदः सौख्यं कल्याणः कलतां वरः आरोग्यकारणं सिद्धिर् ऋद्धिर्बृद्धिर्बृहस्पतिः हिरण्यरेता आरोग्यं विद्वान् ब्रध्नो बुधो महान्
प्राणवान् धृतिमान् धर्मो कर्मकर्ता रुचिप्रदः सर्वप्रियः सर्वसहः सर्वशत्रु विनाशनः प्रांशुर्विद्योतनोद्योतः सहस्रकिरणः कृते केयूरे भूषणोद्भासे भासितो भासनो नलः शरण्यार्तिहरो होता खद्योतः खगसत्तमः सर्वद्योतो भवद्योतः सर्वद्युतिकरो मतः कल्याणः कल्याणकरः कल्यः कल्यकरः कविः कल्याणकृतकल्यवपुः सर्वकल्याणभाजनं शान्तिप्रियः प्रसन्नात्मा प्रशान्तः प्रशमप्रियः उदारकर्मा सुनयः सुवरचा वर्चसोज्ज्वलः वर्चस्वी वर्चसामीषस्त्रैलोक्येषो वशानुगः तेजस्वी सुयशा वर्ष्मी वर्णाध्यक्षो बलिप्रियः यशस्वी तेजो निलयस् तेजस्वी प्रकृतिस्थितः आकाशगः शीघ्रगति राशुगो गतिमान् खगः गोपतिर्ग्रह देवेषु गोमानेकः प्रभञ्जनः जनिता प्रजनो जीवो दीपः सर्वप्रकाशकः सर्वसाक्षी योगनित्यो नभस्वानसुरान्तकः रक्षोघ्नो विघ्नशमनः किरीटे सुमनः प्रियः मरीचिमाली सुमतिः कृताभिख्यविशेषकः शिष्टचारी शुभाकारः स्वचाराचारतत्परः मन्दारो माठरो वेणुः शुधापः श्मपतिर्गुरुः सुविशिष्टो विशिष्टात्मा विधेयो ज्ञानशोभनः महाश्वेतः प्रियो ज्ञेयः सामगो मोक्षदायकः सर्ववेदप्रगीतात्मा सर्ववेदलयो महान् वेदमूर्तिश्चतुर्वेदो वेदभृद्वेदपारगः क्रियावानसितो जिष्णुर वरीयांशुर्वरप्रदः व्रतचारी व्रतधरो लोकबन्धुरलङ्कृतः अलङ्काराक्षरो वेद्यो विद्यावान् विदिताशयः आकारो भूषणो भूष्यो भूष्णुरभुवनपूजितः चक्रपाणिरध्वजधरः सुरेशो लोकवत्सलः वाग्मिपतिर्महाबाहुः प्रकृतिर्विकृतिर्गुणः अन्धकारापह श्रेष्ठो युगावर्तो युगादिकृत अप्रमेयः सदा योगी निरहंकार ईश्वरः शुभप्रदः शुभशास्ता शुभकर्मा शुभप्रदः सत्यवान् श्रुतिमानुच्चैर् नकारो बृद्धिदो नलः बलभृद्बलो बन्धुर मतिमान् बलिनां वरः अनंगो नागराजेन्द्रः पद्मयोनिर्गणेश्वरः संवत्सर ऋतुर्नेता कालचक्रप्रवर्तकः पदमेक्षणः पद्मयोनिः प्रभावानमरः प्रभुः सुमूर्तिः सुमतिः सोमो गोविन्दो जगदादिजः पीतवासाः कृष्णवासाः दिग्वाशास्त्विन्द्रियातिगः अतीन्द्रियोऽनेकरूपः स्कन्दः परपुरञ्जयः शक्तिमाञ्जल्धृग्भाग्स्वान् मोक्षहेतुरयो निजः सर्वदर्शेजितादर्शो दुःस्वप्नाशुभनाशनः माङ्गल्यकर्ता तरणिर्वेगवान् कष्मलापः स्पष्टाक्षरो महामन्त्रो विशाखो यजनप्रियः विश्वकर्मा महाशक्तिर्द्युतिरीशो विहङ्गमः विचक्षणो दक्ष इन्द्रः प्रत्यूषः प्रियदर्शनः अखिन्नो वेदनिलयो वेदविद्वितराशयः प्रभाकरो जितरिपुः स्वजनो ऋणसारथिः कुनाशी सुरतः स्कन्दो महितो भीमतो गुरुः ग्रहराजो ग्रहपतिर् ग्रहनक्षत्रमण्डलः भास्करः सततानन्दो नन्दनो नरवाहनः मङ्गलोऽथ मङ्गलवान् माङ्गल्यो मङ्गलावहः मङ्गल्यचारुचरितः शीर्णः सर्वव्रतो व्रते
चतुरमुखः पद्ममाली पूतात्मा प्रणतार्तिहां अकिंचनः सतामीशो निर्गुणो गुणवान् शुचिः संपूर्णः पुंडरीकाक्षो विधेयो योगतत्परः सहस्रांशुः कृतुमतिः सर्वज्ञः सुमतिः सुवाक् सुवाहनो माल्यदामां कृताहारो हरिप्रियः ब्रह्मा प्रचेताः प्रथितः प्रयतात्मा स्थिरात्मकः शतविन्दुः शतमुखो गरीयाननलप्रभः धीरो महत्तरो विप्रः पुराणपुरुषोत्तमः विद्याराजाधिराजो हि विद्यावान् भूतिदः स्थितः अनिर्देश्य वपुः श्रीमान् विपाम्पा बहुमङ्गलः स्वस्थितः सुरथः स्वर्णो मोक्षदो बलिकेतनः निर्द्वन्द्वो द्वन्द्वः सर्गः सर्वगः सम्प्रकाशकः दयालुः सूक्ष्मधीः शान्तिः क्षेमाक्षेमस्थितिप्रियः भूधरो भूपतिर्वक्ता पवित्रात्मा त्रिलोचनः महावराहः प्रियकृद्दा दाता भोक्ता भयप्रदः चक्रवर्ती धृतिकरः सम्पूर्णोऽर्थमहेश्वरः चतुर्वेदधरो चिन्त्यो विनिन्द्यो विविधाशनः विचित्ररथ एकाकी सप्तसप्तिः परात्परः सर्वोददिस्थितिकरः स्थितिस्थेयः स्थितिप्रियः निष्कलः पुष्कलो विभुर वसुमान् वासवप्रियः पशुमान् वासवस्वामी वसुधामा वसुप्रदः बलवान् ज्ञानवास्तात्व ओंकारस्त्रिषु संस्थितः संकल्पयोनिर्दिनकृद भगवान् कारणापहः नीलकंठोधनाध्यक्ष चतुर्वेदप्रियं वदः वषट्कारोद्गाता होता स्वाहाकारो हुता हुतिः जनार्दनो जनानन्दो नरो नारायणोऽम्बुदः संदेहनाशनो वायुर तन्वी सुरनमस्कृतः विग्रही विमलो विन्दुर विशोको विमलद्युतिः द्युतिमान् द्योतनो विद्युद विद्यावान् विदितो वली धर्मदो हिमदोहास कृष्णवर्मा सुताजितः सावित्री भावितो राजा विश्वामित्रो घृणिर्विराट सप्तार्चिः सप्ततुरगः सप्तलोक नमस्कृतः सम्पूर्णोऽथ जगन्नाथः सुमनाः शोभनप्रियः सर्वात्मा सर्वकृत्सृष्टिः सप्तिमान् सप्तमी प्रियः सुमेधा मेधिको मेध्यो मेधावी मधुसूदनः अङ्गिरः पतिः कालज्ञो धूमकेतुः सुकेतनः सुखी सुखप्रदः सौख्यं कामी कान्तिप्रियो मुनिः सन्तापनः सन्तपनम् आतपस्तपसां पतिः उमापतिः सहस्रांशुः प्रियकारी प्रियङ्करः प्रीतिर्विमन्युरम्भोत्थः खञ्जनो जगतां पतिः जगत्पिता प्रीतमनाः सर्वः खरवो गुहोचलः सर्वगो जगदानन्दो जगन्नेता सुरारिहा श्रेयः श्रेयस्करो ज्यायान् महानुत्तम उद्भवः उत्तमो मेरुमेयोऽथ धरणो धरणीधरः धराध्यक्षो धर्मराजो धर्माधर्मप्रवर्तकः रथाध्यक्षो रथगतिस्तरुणस् तनितिनो नलः उत्तरोनुत्तरस्तापि अवाक्पतिरतां पतिः पुण्यसङ्कीर्तनः पुण्यो हेतुरलोकत्रयाश्रयः स्वरभानुर्विगतरानन्दो विशिष्टोत्कृष्टकर्मकृत व्याधिप्राणाशनः क्षेमः शूरः सर्वजितां वरः एकरथो रथाधीशः पिता शनैश्चरस्य हि वैवस्वत गुरुर्मृत्युर् धर्मनित्यो महाव्रतः प्रलम्बहारा सञ्चारी प्रद्योतोद्योतितानलः सन्तापहृतपरो मन्त्रो मन्त्रमूर्तिर्महाबलः श्रेष्ठात्मा सुप्रियः शम्भुर मरुतामीश्वरेश्वरः संसारगतिविच्चेत्ता संसारार्णवतारकः सप्तजिह्वः सहस्रार्ची रत्नगर्भोपराजितः धर्मकेतुरमेयात्मा धर्माधर्मवरप्रदः
लोकसाक्षी लोकगुरुर् लोकेशश्चण्डवाहनः धर्मयूपो यूपवृक्षो धनुर्ष्पाणिर्धनुर्धरः पिनाकदृङ्होत्साहो महामायो महाशनः वीरः शक्तिमतां श्रेष्ठः सर्वशस्त्रवृताङ्गवरः ज्ञानगम्यो दुराराध्यो लोहिताङ्गो विवर्धनः खगोन्धो धर्मदो नित्यो धर्मकृच्चित्रविक्रमः भगवानात्मवान् मन्त्रक्षरो नीललोहितः एकोनेकस्त्रयी कालः सविता सिमितञ्जयः शारङ्धन्वानलो भीमः सर्वप्रहरणायुधः सुकर्मा परमेष्टी च नाकपाली दिविस्थितः वदान्यो वासुकीर्दैद्यः आत्रेयोऽथ विपराक्रमः द्वापरः परमोदारः परमो ब्रह्मचर्यवान् उदेच्य वेषो मुकुटी पद्महस्तो हिमांशुभृत सितः प्रसन्नवदनः पद्मोदरनिभाननः सायं दिवा दिव्यवपुर निर्देश्यो महालयः महारथो महानीशः शेषः सत्त्वरजस्तमः धृतातपत्र प्रतिमो विमर्षि निर्णयः स्थितः अहिंसकः शुद्धमते रद्वितीयो विवर्धनः सर्वदो धनदो मोक्षो विहारी बहुदायकः चारुरात्रि हरो नाथो भगवान् सर्वगो व्ययः मनोहर वपुः शुभ्रः शोभनः सुप्रभावनः सुप्रभावः सुप्रतापः सुनेत्रो दिग्विदिक्पतिः राज्ञी प्रियः शब्दकरो ग्रहे शस्तिमिरापहः सैंहिकेय रिपुरदेवो वरदो वरनायकः चतुर्भुजो महायोगी योगीश्वरपतिस्तथा अनादिरूपो दितिजो रत्नकान्तिः प्रभामयः जगत्प्रदीपो विस्तीर्णो महाविस्तीर्णमण्डलः एकचक्ररथ स्वर्ण रथस्वर्णशरीरधृक निरालम्बो गगनगो धर्मकर्मप्रभावकृत धर्मात्माकर्मणां साक्षी प्रत्यक्षः परमेश्वरः मेरुसेवी सुमेधावी मेरुरक्षाकरो महान् आधारभूतो रतिमास् तथा च धनधान्यकृत पापसन्तापकर्ता च मनोवाञ्छितदायकः रोगहर्ता राज्यदायी रमणीय गुणोन्द्रिणी कालत्रयानन्तरूपो मुनिवृन्द नमस्कृतः सन्ध्यारागकरः सिद्ध सन्ध्यावन्दनवन्दितः साम्राज्यदाननिरतः समाराधनतोषवान् भक्तदुःखक्षयकरो भवसागरतारकः भयापहरता भगवान् न प्रमेयः पराक्रमः मनुस्वामी मनुपतिर् मान्यो मन्वन्तराधिपः एतत्ते सर्वमाख्यातं यनमां त्वं परिपृच्छसि नाम्नां सहस्त्रं सवितुः पाराशर्यो यदाहमे तन्यं यशस्यमायुष्यं दुःखदुःस्वप्ननाशनं बन्धमोक्षकरं चैव भानोर्नामानुकीर्तनात् यस्त्विदं शृणुयान्नित्यं पठेद्वाप्रयतो नरः अक्षयं सुखमन्नाद्यं भवेत्तस्योपसाधितं नृपाग्नितस्करभयं व्याधितो न भयं भवेत् विजयी च भवेन्नित्य माश्रयं परमाप्नुयात् कीर्तिमान् सुभगो विद्वान् स सुखी प्रियदर्शनः जीवेद् वर्षशतायुश्च सर्वव्याधि विवर्जितः नाम्नां सहस्रमिदमन्शुमतः पठेद्यः प्रातः शुचिरनियमवान् सुसमृद्धियुक्तः दूरेण तं परिहरन्ति सदैव रोगाः भूताः सुपर्णमिव सर्वमहोरगेन्द्राः